पितृणामालयं पुण्यं हयशीर्षं महात्मनां सर्वपापहरं दिव्यं तथा चैव चरंकटं वाराहपर्वतं पुण्यं पुण्यं पञ्चनदं तथा कालांजनं सकोकर्णं केदारं समहालयं नारायणस्य च स्थानं सपुण्यं बादरिकाश्रमं सुगन्धांशतकुम्भांश्च कालिकाश्रममेव च शाकंभरीं ललितिकां शालिग्रामं पृथूदकं सुवर्णाख्यं रुद्रकोटिं प्रभासं सागरोदकम् इन्द्रमार्गं मतंगस्य वापीं पापप्रसूदिनीं अगस्त्यस्याश्रमं पुण्यं तथा तण्डुलिकाश्रमम् जम्बुमार्गं तथा पुण्यं पुण्यं वाराणसीं तथा तथैव जाह्नवीं देवीं गंगां गगनमेखलां यमुनां यमपाशग्नीं शतद्रुन्द्रुतगामिनीं शरयूं युपसंपन्नां तथा देवीं सरस्वतीं गोदावरीं वैतरणीं गोमतीं बाहुदामपि वेदस्मृतिं सर्वर्णांसां ताम्रवर्णोत्पलावतीं क्षिप्रां स नर्मदांशोणां परोष्णीं च महानदीं इक्षुमतीं सरज्वां च दुर्गां शतशिलामपि कावेरीं ब्राह्मणीं गौरीं कम्पनां तमसां तथा गङ्गासागरसन्धिं च सिन्धुसागरसङ्गमं भृगुतुङ्गं विशालां च कुब्जां ब्रह्मैवतं तथा गङ्गाद्वारे कुशावर्तं बिल्वकन्नीलपर्वतं तथा कनखलं तीर्थं तीर्थान्यन्यानि पार्थिव तीर्थयात्रागतं श्रुत्वा कश्यपं पन्नगाधिप नीलो जगामतं द्रष्टुं तीर्थे कनखले तदा स गत्वा पितरं दृष्ट्वा पितुः पादौ निपीड्य च निवेद्य नामधेयं स्वं ववन्दे भुजगाधिप पित्रा मूर्धन्युपाध्याय पूजितः स यथा विधि न्यषीदत् तदा भृश्यां कौश्यां स तदनुन्यया उपविष्टस्तदा नागो विज्ञापयत् कश्यपं पितरं तपसां स्थानं यत्तच्छृणु नराधिप तीर्थान्यनुगचरन्तं हि श्रुत्वाहं धर्मवत्सलम् भवन्तं सहसा प्राप्तः शुश्रूषार्थी द्विजोत्तमा पूर्वदेशे त्वया ब्रह्मन् दक्षिणे पश्चिमे तथा दृष्टानि सर्वतीर्थानि यास्यामस्तोत्तरां दिशम् तत्र मद्रेषु तीर्थ्यानि सन्ति पुण्यानि मानद तथा च पर्वतश्रेष्ठे हिमावत्यचलोत्तमे विपाशापापशमनी शश्वच्छेष
प्रदाशिवा देवलोक प्रदास्माने नदी देवहृदा तथा तथा पापहरो देवो हरश्च हरिरीश्वरः तथा च संगमः पुण्यः करवीरपुरं प्रति तत्र देवहृदायाति विपाशान्निं नवोत्तमाम् विपाशायां तथा पुण्यं सततं कालिकाश्रमम् इरावती तथा पुण्या सर्वकल्मषनाशिनी रेवत्यांच विशेषेण तथाष्टम्यां विशेषतः षष्टिस्तीर्थसहस्राणि वसन्त्येकामिरावतीम् कुम्भावसुन्दः पुण्योदः पुण्योदा देविका नदी नित्यमेव तथा पुण्यो विश्वमित्रो महानदः उद्दाख्यस्तु महापुण्यः सङ्गमाश्च पृथक् पृथक् इरावत्यां तथा पुण्यं देविकायां तथैव च यैव देवीर्हृमासैव देविका प्रथिता भुवि मद्राणामनुकम्पार्थं भवद्भिरवतारिता यान् दृष्ट्वा मानवः पूतो भवतीह न संशयः इन्द्रमार्गः सोमतीर्थं पुण्यमम्बुजनस्थता सुवर्णबिन्दुस्तत्रैव हरस्यायतनं शुभम् स्कन्दस्यायतनं तत्र सर्वपापनिःशोधनम् उमापतिस्तथा पुण्यो रुद्रतीर्थं तथैव च दुर्गाद्वारं तु पुण्योदं कोटितीर्थं तथैव च रुद्रस्य तीर्थं कामाख्यं पुष्पन्यासं तथैव च पुण्यं हंसपदं प्रोक्तं ऋषिरूपं च मानद सर्वत्र देविका तीर्थं क्षेत्रं क्रोशचतुष्पयतयम् यत्र कूपतटाकाख्यं पुण्यं सर्वमशेषतः आपगा च नदी पुण्या तोषितोषितभास्करा चन्द्रांशुशीतलज्जला चन्द्रभागा सरिद्वरा पुण्यं वै चन्द्रभागायास्तीर्थं वै वाटिलामुखम् शङ्खमर्दलनामा च तथा पापनिषोदना गुह्येश्वरस्य तमुख इष्टिकापथ एव च कदम्बेशस्तथा पुण्यक्षेत्रं चैव समन्ततः यावच्छतुमुखं तीर्थं यावतीर्थं गुह्येश्वरं तावच्छेत्रं समं पुण्यं वाराणस्याथवाधिकम्।